शास्त्रयोनित्वात् ओम्। इदानीं तस्य सूत्रस्य व्याख्यानं करणीयम्। अवतरणिका भाष्यमपि समाप्तमभूत्। अतः भगवतः उपनिषद्वेद्यत्वं वा अथवा अनुमानादिभिरपि तस्य वेदनं भवति वा इत्यादिकं तदेव उक्तम्। उपनिषदा प्रतिपाद्यते। उपनिषदः श्रूयते? हरे नमः। ओम तत्र अत्र सर्वदा पूर्वं किमुक्तम्? उपनिषदा प्रतिपाद्यते इति उक्तम्। स तु भगवान् औपनिषदः पुरुषः, केवलम् उपनिषदैकगम्यः। अतः अनुमानादिवेद्यत्वं भगवतः नाङ्गीक्रियते इति इदानीम् उत्तरत्र उच्यते। ओम शास्त्रयोनित्वात् ओम इति। शास्त्रयोनित्वात् सूत्रस्य अर्थः कः इति चेत् तदपि भाष्ये एव उक्तं वर्तते। ईक्षतेर्न इत्यतः न इति आकृष्यम्। ओम ईक्षतेर्न शब्दम् ओम इति उत्तरत्र सूत्रं भवति। तस्मात् न इति तस्मादेव आकर्षणं करणीयम्। अतः न शास्त्रयोनित्वात् इति सूत्रं भवति इदानीम्। अर्थात् परब्रह्म भवति श्रीकृष्णः, स एव उपासनीयः। अतः तदेव अत्र गोविन्दभाष्ये उक्तं मुमुक्षुभिः असौ न अनुमेयः। कुतः? शास्त्र इति। शास्त्रं नाम उपनिषते। योनिः बोधहेतुः यस्य तत् शास्त्रयोनि। अर्थात् उपनिषदादिकं भगवतज्ञानं सम्पादयितुं कारणं भवति इत्यर्थः। तस्मात् शास्त्रयोनित्वात् इति उच्यते। अर्थात् उपनिषद्बोध्यत्व श्रवणात् इत्यर्थः। उपनिषद्बोध्यत्वं तस्य भगवतः उक्तं वर्तते। अतः भगवतः अनुमेयत्वं न कथनीयम् इत्यर्थः। अन्यथा औपनिषदसमाख्या विरोधः। एवं यदि न भवति, अर्थात् उपनिषदैकगम्यत्वं यदि न उच्यते, यदि न अङ्गीक्रियते, तर्हि अनुमानेनापि ईश्वरसिद्धिर्भवति, ईश्वरस्य ज्ञानं भवति इत्यद्यङ्गीक्रियते, तर्हि उपनिषत्समाख्या विरोधः। उपनिषदि एवम् उक्तम्। आत्मा वारे द्रष्टव्य श्रोतव्यो मंतव्यो निदिध्यासितव्यः इति बृहदारण्यकोपनिषदि एतदुक्तम्। एवञ्च मंतव्यः इति श्रुत्या तु
स्वानुसारितर्को अभ्युपगतः तदेव उच्यते श्रोतव्यो मन्तव्यो निदिध्यासितव्यः इति श्रुतौ छान्दोग्यश्रुतौ एव उक्तं वर्तते। अतः भगवतः ज्ञानम् उपनिषदेकगम्यत्वं भगवतः ज्ञानम् उपनिषदा सम्पादनीयम् इत्येव अर्थः तदत्र उच्यते। वेदवेद्यत्व अवगमात् इत्यर्थः। न वेदविन्मनुते तं बृहन्तं सर्वानुभवम् आत्मानं साम्पराये इति श्रुतिर्वर्तते। न अवेदविन्मनुते तं बृहन्तं सकलगुणपरिपूर्णं ब्रह्म यद्वर्तते तद्ब्रह्म अवेदवित् न मनुते वेदज्ञानं विना तस्य ज्ञानं न भवति इति स्फुटं नावेदविन्मनुते तं बृहन्तम् अवेदवित् न मनुते इति स्फुटतया मानान्तरप्रच्छेदः उक्तः। अतः उपनिषदैकगम्यत्वं भगवतः अङ्गीकरणीयं न पुनः अनुमानादिभिः इदं ब्रह्म वेद्यम् इति न वक्तव्यम्। तदेव उक्तं शास्त्रयोनित्वात् इति। शास्त्र इत्यादिषु हेत्वादिप्रतीकेन हेतुत्वादिबोधयन् भाष्यकृत् समाख्याख्याकर्तृत्वं स्वस्य व्यञ्जयति। एकाक्षरकृतं गौरवं त्वन्तु न अपनयसि ननु स्वपक्किकासु बह्वीषु बहुक्षरकृतं गौरवम् अस्ति तत्कथं नापनीतम् इति चेत् न स्वतन्त्रेच्छत्वात् एतदुच्यते। इदानीम् अत्र किञ्चिदिव प्रश्नं कृत्वा अस्य उत्तरमपि अत्रैव दीयते। शास्त्रयोनित्वादिति उक्तं वेदवेद्यत्वं वेदवेद्युत्वं तस्य उक्तम्। अर्थात् अयम् इदं ब्रह्म श्रुत्या एव प्रतिपादनीयम् इति उक्तम्। यः वेदज्ञो न भवति तस्य ब्रह्मज्ञानं न भवति इति स्फुटतया तस्य निषेधोऽपि कृतः इत्यादिकमपि उक्तम्। इदानीम् एतदुच्यते ओम शास्त्रयोनित्वात् ओम इति सूत्रं वर्तते। इदानीम् आरम्भे भाष्ये किमुक्तम् इति चेत् उत्तरत्र यत् सूत्रं वर्तते तस्मात् सूत्रात् न इति अत्र आकृष्यते इति उक्तम्। एवञ्च न इति पदस्य आकर्षणं विधाय अन्वयः यदि क्रियते तर्हि एकस्य अक्षरस्य उल्लेखः यदि भवति तर्हि गौरवं भवति। यदि तदेव अत्र एतदुच्यते यदि तस्य अपकर्षणं यदि क्रियते एकाक्षरकृतं गौरवं भाष्यकृत समाख्याख्या कर्तृत्वं स्वस्य व्यञ्जे एकाक्षरकृतं गौरवं त्वन्तु नापयसि न अपनयसि ननु तदेव अत्र विशेषरूपेण उच्यते। नेतरोनुपपत्तेः इत्यस्मात् सूत्रात् न इति तत्र ईक्षते नाशब्दम् इत्यस्मात् सूत्रात् यदि न इति एकाक्षरस्य अनुवृत्तिर्भवति तर्हि अन्यथा भाष्ये एतत् सर्वं विशेषरूपेण न उल्लिखितं। पूर्वापर अविरोधेन कोऽर्थोऽत्र अभिमतो भवेत्
इत्याद्यूहनं तर्कः शुष्कतर्कं तु वर्जयेत् मन्तव्यः इति श्रुत्या तु स्वानि तर्को अभ्युपगतः। अत्र भाष्ये किमुच्यते? मन्तव्यः इति श्रुत्या तत्र मननं करणीयम् इति वर्तते। एवञ्च तर्कः अभ्युपगतः भवद्भिरपि। एवञ्च केवलम् उपनिषदैकगम्यत्वं कथं वा उच्यते इति प्रश्नस्य इदमुत्तरम्। श्रुत्यनुसारि यः तर्कः वर्तते स तु तर्कः अस्माकम् अभिमतः। एवञ्च आगमानुकूलतर्कस्य अस्माभिरङ्गीकृतत्वं वर्तते। शुष्कतर्कं तु वर्जयेत् इति वर्तते। तदेव उच्यते पूर्वापरविरोधेन कोऽर्थोऽत्राभिमतो भवेत् इत्याद्यूहनं तर्कः शुष्कतर्कं तु वर्जयेत् इति श्रुतिरेव वदति। अतः गौतमादि मुनिभिः शुष्कं यत् तर्कं स्वीकृतं वर्तते तादृशतर्कस्य हेयत्वम् उत्तरत्रापि वक्ष्यते। ओम तर्क अप्रतिष्ठानात् ओम इत्यस्मिन् सूत्रे। तस्मात् वेदान्ताद्धि असौ ध्येयः। अतः भगवतः न अनुमानवेद्यत्वं किन्तु केवल उपनिषद्वेद्यत्वम् इति उच्यते। इदमेव अदृष्टं प्रमाणम् इति सूत्रयति श्रुतेस्तु शब्दमूलत्वात् इति। इत्थञ्च हरेः आत्ममूर्तित्वम् अनुभूतेः अनुभवितत्वं स्वात्मक धर्माधिष्ठानशालित्वं जगत्कर्तृ निर्विकारत्वं वा इत्यादि श्रूयमाणरूपतया तस्य उपासनं सिद्ध्यति इत्यादिकम् अत्र भाष्ये विशेषरूपेण उक्तम्। अस्य अर्थः कः? एवञ्च अस्माभिरपि ब्रह्मज्ञानानुकूलः तर्कः यः वर्तते तस्य अङ्गीकरणं क्रियते, अन्यत् न क्रियते इति ओम तर्क अप्रतिष्ठानादित्यादि सूत्रेषु अस्माभिः उच्यते इत्यादिकम् उक्तम्। एवञ्च मन्तव्यः इत्यस्य अर्थः कः? वेदान्तवाक्येनैव मननं करणीयम्। तत्र उपास्यः कः यः वर्तते ब्रह्म वर्तते तस्य ध्यानादिकं करणीयम् इति उत्तरत्र उच्यते अस्माभिः। एवञ्च शब्दप्रमाणेन अर्थात् उपनिषदैकगम्यत्वम् अस्माभिः स्वीक्रियते, तर्कगम्यत्वं न स्वीक्रियते। कुतः इति प्रश्ने अनुमाने पुनः दोषाः भवन्ति। यत्किमपि अनुमानम् अस्माभिरङ्गीक्रियते तत्रापि दोषाः भवेयुः। अदृष्टे अर्थे तर्कस्य प्रयोगे अनुमानं यत् क्रियते तत्र दोषबाहुल्यं वक्तुं शक्यते। अतः तद्विहाय केवलम् उपनिषदैकगम्यत्वम् अस्माभिः स्वीक्रियते इत्युच्यते। तत्रापि शब्देन वेद्यते इत्यत्र कीदृशः शब्दः? श्रुतिः अर्थात् आगमः इत्युच्यते। एवञ्च वेदैकवेद्यत्वं भगवतः उच्यते, न पुनः अन्यशब्दवेद्यत्वम्। तत्र निर्दोषशब्दः प्रमाणम् इति उक्तम्। दोषरहित
शब्दः एव अस्माकं प्रमाणं भवति। अतः अस्माभिरपि उपनिषत् इति यद् अस्माभिः स्वीकृतं तत्र वेदत्वात् स्वतःप्रामाण्यम् अङ्गीकृतम्, अपौरुषेयत्वम् अङ्गीकृतम्, पुरुषकृतदोषाः तत्र न भवन्ति इति दृष्ट्या उपनिषदैकगम्यत्वं यद्यङ्गीक्रियते तर्हि दोषाय न भवति इति उच्यते। अत्र टीकायां पुनः बहु उक्तं वर्तते। बहवः विषयाः अत्र स्वीकृताः, अन्यान्यविषयाः। इदानीम् उत्तरत्र एवं चिन्त्यते, इदानीम् एकाक्षरस्य यदि आकर्षणं क्रियते तर्हि गौरवः दोषः भवति इति प्रश्नं विधाय तदुच्यते एकाक्षरकृतं गौरवं त्वन्तु न अपनयसि, तत्र न गच्छति किल। ननु स्वपक्किकासु बह्वीषु बह्वक्षरकृतं गौरवमस्ति, तत् कथं नापनीतम् इति चेत् न स्वतन्त्रेच्छुत्वात् तदुच्यते। अत्र एकाक्षरकृतं दोषः गौरवदोषः यद्यपि भवति, परन्तु अद्वैतवादेपि तत्रापि उपनिषत्सु बह्वक्षराणाम् आकर्षणं क्रियते, एवञ्च तत्रापि गौरवदोषः भवत्येव। अतः तत्र कथं तस्य उत्तरं दातुं शक्यते इति तं प्रत्येव पुनः प्रश्नः क्रियते तत्र। एवञ्च तत्र बहु अक्षरकृतगौरवदोषस्य परिहारः भवता न कृतः कुतः? अतः यदि उच्यते स्वतन्त्रेच्छत्वात्, मुनयः स्वतन्त्रेच्छावन्तः, अतः स्वाधीन इच्छाः मुनयः भवन्ति, अतः तदुपरि पुनः प्रश्नं कर्तुं न शक्यते। अतः तत्र बहूनाम् अक्षराणाम् अनुकर्षणेपि गौरवदोषः न भवति इति उच्यते। उपनिषत् समाख्या विरोधः, अर्थात् उपनिषत् पदस्य अत्र प्रकृतिप्रत्यय प्रयोगस्य अत्र यद्यपि विरोधः भवति, अत्र एतत् सर्वं वक्तव्यं वा न वा इति चिन्तयन् अस्मि। एकनिमेषः। अतः
अत्र इत्याद्यूहनं तर्कः शुष्कतर्कन्तु वर्जयेत्याश्रुतेः गौतमादिशुष्कतर्कहेत्वन्तु वक्षते ओं तर्क अप्रतिष्ठानाद् इत्यस्मिन् सूत्रे तस्माद् वेदान्ताद् विदित्वा असौ ध्येयः इति भाष्ये एवमुक्तम्। एवञ्च शुष्कतर्केण ज्ञातुं न शक्यते इति दृष्ट्या केवलं वेदान्तादेव अस्य ज्ञानं सम्पाद्य अनन्तरं ध्यातुं शक्यते इति उक्तम्। इदमेव अदुष्टं प्रमाणम् इति सूत्रयति। अतः वेदादिकं यद्वर्तते तददुष्टं प्रमाणं भवति। श्रुतेः ओं श्रुतेस्तु शब्दमूलत्वात् इत्यादि सूत्रेषु वेदानाञ्च अदुष्टत्वं प्रतिपादितं वर्तते। एवञ्च इत्थञ्च हरेः आत्ममूर्तित्वम् अनुभूतेतर आत्ममूर्तित्वम् अनुभूतेः अनुभवितृत्वं स्वात्मकधर्माधिष्ठानशालित्वं जगत्कर्तृ निर्विकारत्वञ्च इत्यादि श्रूयमाणरूपतया तस्य उपासनं सिद्ध्यति। एवञ्च शास्त्रयोनित्वादित्यनेन भगवतः ज्ञानं शास्त्रेणैव अस्माकम् उपपद्यते सम्पद्यते इत्युक्त्वा एवञ्च शास्त्रैः कीदृशस्य हरेः अस्माकं ज्ञानं भवति कथं वा सः हरिः ध्यातुं शक्यते इति चेत् इत्थञ्च हरेः आत्ममूर्तित्वं सः आत्मा इति तस्य ध्यानं कर्तुं शक्यते। अनन्तरं तस्य आत्मविग्रहस्वरूपत्वं अनन्तरं साक्षित्वम् अपि च अभिन्नगुणवत्वं निर्विकारत्वं सृष्टिकर्तृत्वम् इत्यादि रीत्या शास्त्रीयवचनद्वारा तस्य उपासनां कर्तुं शक्यते। इत्थञ्च हरेः आत्ममूर्तित्वम् अनुभूतेः अनुभवितृत्वं स्वात्मकधर्माधिष्ठानशालित्वम् इत्यस्य अर्थः कः? भगवति ये धर्माः सन्ति ज्ञानानन्दादयः धर्माः सन्ति ते धर्माः भगवता नैव भिन्नाः अभिन्नधर्मकत्वम् इत्यर्थः। एवञ्च तस्य भगवतः तद्धर्माणाञ्च अत्यन्ताभेदः शास्त्रे अङ्गीकृतः। अतः स्वात्मकधर्माधिष्ठानशालित्वम् अतः धर्मस्वरूपत्वं गुणस्वरूपत्वं भगवतः गुण अधिष्ठानत्वञ्च उभयमपि अस्माभिरङ्गीक्रियते। गुणस्वरूपत्वं सत्यं ज्ञानमनन्तं ब्रह्म इत्युक्तदिशा सत्यस्वरूपत्वं ज्ञानस्वरूपत्वं वर्तते। ज्ञान अधिष्ठानत्वमपि अङ्गीकृतं। सत्यस्वरूपत्वे ज्ञानस्वरूपत्वे सत्यपि तत्र विशेषबलात् ज्ञानवत्वं गुणवत्वम् इत्यादिकम् अङ्गीकर्तुं शक्यते। अतः स्वात्मकधर्माधिष्ठानशालित्वम् स्वरूपभूतः ये धर्माः सन्ति तेषां धर्माणाम् अधिष्ठं भवति इदं ब्रह्म इति स्वात्मकधर्माधिष्ठानशालित्वम् अङ्गीकर्तुं तेन रूपेण उपासनां कर्तुं शक्यते। अपि च जगत्कर्तृत्वम् जगतः सृष्टिस्थितिश्च संहाराः नियतिज्ञानमावृतिः बन्धमोक्षावपि ह्यासु श्रुतिसूक्ता हरेः सदा इति वर्तते। अतः सृष्ट्यादि अष्टकर्तृत्वं रूपेण भगवतः उपासनां कर्तुं शक्यते। अपि च निर्विकारत्वं
कदापि ब्रह्मणः नाशो न भवति, देहतोऽपि नाशो नास्ति, स्वरूपतोऽपि नाशो नास्ति इति निर्विकारस्तु रूपेणापि इत्यादि श्रूयमाणरूपतया तस्य उपासनं सिद्ध्यति। एवञ्च भगवतः एतादृशरूपेण उपासनं सिद्ध्यति। तत्राह न खलु तावत् वेदान्तवाक्य गणः प्रयोगयोग्यः सिद्धार्थबोधकत्वेन प्रयोजनशून्यत्वात् सप्तद्वीपावसुन्धरा इत्यादि वाक्यवत्। तत्राह इदानीम् अत्र एवं प्रश्नः क्रियते, न खलु तावत् वेदान्तवाक्यगणः प्रयोगयोग्यः सिद्धार्थबोधकत्वेन प्रयोजनशून्यत्वात्। अत्र इदानीं पूर्वपक्षः एवं क्रियते। कथं क्रियते? एवं रूपेण अस्माभिः शास्त्रोक्तवचनैः एवं रूपेण उपासनां कर्तुं शक्यते इति अस्माभिः उक्तम्। अस्मिन् विषये यः कोऽपि एवं वदति, समस्त वेदान्तवाक्यानि यानि उपलभ्यन्ते तानि प्रयोगयोग्यानि न भवन्ति इति पूर्वपक्षः। कुतः इति चेत् सप्तद्वीपा वसुन्धरा इति वाक्यं वर्तते। इदं वाक्यं किम् उच्यते? सप्तद्वीपा वसुन्धरा इति उच्यते। इयं वसुन्धरा सप्तद्वीपा इति। एवञ्च सप्तद्वीपवत्वं वसुन्धरायाम् अस्माकं सिद्धम्। एवञ्च सिद्धार्थस्य बोधनं पुनः यदि सिद्धार्थस्य पुनः यदि प्रतिपादनं क्रियते तर्हि अस्माकं प्रयोजनं न भवति। यतः अयं तु पदार्थः अस्माकं सिद्धः। एवञ्च सिद्धार्थस्य बोधनं कर्तुं न शक्यते। एवमेव ब्रह्म च अस्माकं सिद्धं वर्तते। तादृशब्रह्मणः वेदवाक्यैः यदि ब्रह्मणः उपदेशः क्रियते, वेदवाक्यैः यदि ब्रह्म उपपाद्यते प्रतिपाद्यते तर्हि सिद्धस्य ब्रह्मणः प्रतिपादनेन प्रयोजन अभावात् तेषां वाक्यानां प्रयोगशून्यत्वं प्रयोगयोग्यत्वं नास्ति इति आपादनं कर्तुं प्रवृत्ताः मीमांसकाः। तत्राह न खलु तावत् वेदान्तवाक्यगणः प्रयोगयोग्यः सिद्धार्थबोधकत्वेन प्रयोजनशून्यत्वात् सप्तद्वीपा वसुन्धरा इत्यादि वाक्यवत्। तद्वाक्यस्य प्रयोगेन यथा अस्माकं किमपि प्रयोजनं न भवति, प्रयोजनशून्यत्वात् तद्वाक्यस्य प्रयोगः यथा तत्र प्रयोगयोग्यः न भवति, तद्वदेव सिद्धार्थबोधकत्वेन वेदवाक्यानां भगवत्पराणां वेदवाक्यानां प्रयोगयोग्यत्वं नास्ति इति पूर्वपक्षः क्रियते। प्रवृत्तिनिवृत्ति रूपसाध्यार्थबोधकानि वाक्यानि प्रयोजनवत्वात् प्रयोगयोग्यानि दृष्टानि इति उच्यते। वाक्यानां तात्पर्यं कुत्र भवति? यदि वाक्यं प्रवृत्तिम् उपदिशति अथवा निवृत्तिं बोधयति यदि वाक्यं, तर्ह्येव तस्य वाक्यस्य प्रयोजनवत्वं सिद्ध्यति। प्रवृत्तिनिवृत्तिबोधकत्व अभावे वाक्यानाम् अप्रयोजकत्वं प्रयोजनराहित्यं सिद्ध्यति। तदेव उच्यते प्रवृत्तिनिवृत्तिरूप साध्यार्थबोधकानि वाक्यानि प्रयोजनवत्वात् एवञ्च एतावत्पर्यन्तं यत् वस्तु न सिद्धं साध्यं यद्वस्तु वर्तते तद्विषयकबोधः यदि वाक्येन भवति
तेन तस्य वाक्यस्य पुनः प्रयोजनं सिद्ध्यति। एवञ्च यदि प्रवृत्तिनिवृत्तिबोधकत्वं यदि वाक्ये भवति, बोधकत्वं यदि वाक्यस्य अङ्गीक्रियते तर्हि एव तत्र प्रयोजनम् उपलभ्यते। एवञ्च तद्वाक्यं सार्थकं भवति। इदानीं ब्रह्म इति यद् प्रतिपाद्यते शास्त्रयोनित्वात् इत्यनेन उपनिषदैकगम्यत्वं भगवतः ब्रह्मणः इति उक्तम्। तच्च ब्रह्म अस्माकं पूर्वं सिद्धमेव वर्तते। अतः तद्बोधने वाक्यस्य अनर्थक्यं स्यात्, प्रयोजनं न भवति, प्रवृत्तिमपि न भवति, निवृत्तिमपि न बोधयति। एवञ्च प्रवृत्तिनिवृत्तिबोधक अभावेन प्रयोजनं न भवति। तस्मात् तानि वाक्यानि प्रयोगयोग्यानि न दृष्टानि इति तत्र प्रश्नः मीमांसकैः प्रश्नः क्रियते। अर्थात् वाक्यानां सिद्धार्थबोधकत्वं नास्ति। कार्ये शक्तिः वाक्यानाम्, अतः कार्यताबोधकत्वम् अङ्गीकरणीयम् इति मीमांसकानाम् अभिप्रायः। अतः यदि सिद्धस्य ब्रह्मणः वेदवाक्यानि सिद्धस्य ब्रह्मणः प्रतिपादिकानि भवन्ति, सिद्धार्थस्य पुनः बोधनेन अस्माकं किं प्रयोजनं भवति? एवञ्च ब्रह्म कथं वा सिद्धम् अस्माकम्? एतावत्पर्यन्तं ब्रह्म न सिद्धम् इत्युच्यते चेत् तैरेवमुच्यते। जीवब्रह्मणोः अभेदात् अहम् इति प्रतीत्या जीवः सिद्धः, तस्य च ब्रह्मणश्च अभेदो वर्तते। एवञ्च अहम् अहम् इति उक्त्वा तस्य ब्रह्मणः सिद्धिर्वर्तते एव। एवञ्च तद्बोधनार्थं श्रुतीनाम् उपयोगः न भवेत् इति अत्र पूर्वपक्षः क्रियते। अर्थलिप्सुः नृपं गच्छेत्, मंदाग्निः न जलं पिबेत् इति लोके, स्वर्गकामो यजेत सुरां न पिबेत् इति वेदे च। अतः वेदेषु एवं वाक्यं वर्तते। किं वर्तते? स्वर्गकामो यजेत इति वर्तते। स्वर्गेच्छुः पुरुषः अग्निष्टोमयागं कुर्यात् इति उच्यते। एतत् न ज्ञातम्। अतः कार्यबोधकत्वं वर्तते, प्रवृत्तिबोधकत्वं वर्तते। अतः अस्य वाक्यस्य प्रामाण्यं सिद्ध्यति, सिद्धार्थबोधकस्य वाक्यस्य प्रामाण्यं न सिद्ध्यति इति एतेषाम् अभिप्रायः। एतदेव पुनः आगामिन्यां कक्षायां वयं ब्रूमः। हरये नमः।